श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेत्यालापिनं प्रतिपदं कुरु मे मुकुन्द। जयतु जयतु देवो देवकी नन्दनोऽयम् जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः। जयतु जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु पृथ्वीभारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम्। रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुम् भावे भावे हृदय भवने भावयेयं भवन्तम्। नास्था धर्मे न वसुनिचये नैव कामोपभोगे यद्यद्भव्यम् भवतु भगवन् पूर्वकर्मानुरूपम्। एतत्प्रार्थ्यं मम बहुमतम् जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम्। अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि मरणेऽपि चिन्तयामि। कृष्णा त्वदीय पदपङ्कज पञ्जरान्तमद्यैव मे विशतु मानसराजहंसः। प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम्।
नारदादि मुनिवृन्दवन्दितम्। करचरणसरोजे कान्तिमन्नेत्रमीने करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचिव्याकुले अगाधमार्गे हरिसरसि विगाह्यापीय तेजोजलौघम् हरिसरसि विगाह्यापीय तेजोजलौघम् भवमरुपरिखिन्नम् खेदमद्य त्यजामि भवमरुपरिखिन्नम् खेदमद्य त्यजामि। सरसिजनयने सशङ्खचक्रे सरसिजनयने सशङ्खचक्रे मुरभिदिमा विरमस्व चित्तरन्तुम् सरसिजनयने सशङ्खचक्रे मुरभिदिमा विरमस्व चित्तरन्तुम् सुखतरमपरं न जातु जाने सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् हरिचरणस्मरणामृतेन तुल्यम्। माभीर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः माभीर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिपवः नामीनः प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् ध्यायस्व नारायणम् आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां
भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृ कळत्रत्राणभारार्दितानां सुतदुहितृ कळत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां भवतु शरणमेको विष्णुपोतो नराणाम्। भवजलधिमगाधं दुस्तरं निस्तरेयम् भवजलधिमगाधं दुस्तरं निस्तरेयम् कथमहमिति चेतो मास्मगाः कातरत्वम् कथमहमिति चेतो मास्मगाः कातरत्वम् सरसिजदृशि देवे तावकी भक्तिरेका सरसिजदृशि देवे तावकी भक्तिरेका नरकभिदि निषण्णा तारयिष्यत्यवश्यम् तारयिष्यत्यवश्यम्। तृष्णातो ये मदन पवनोद्धूत मोहोर्मिमाले तृष्णातो ये मदन पवनोद्धूत मोहोर्मिमाले दारावर्ते तनय सहजग्राह संघाकुले च दारावर्ते तनय सहजग्राह संघाकुले च संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन् संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ। माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यानजातम् मास्मार्षं माधवत्वामपि भुवनपते चेतसा पह्नुवानां
मा भुवं त्वत्सपर्याव्यक्तिकररहितो जन्म जन्मान्तरेऽपि। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम्। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम्। पाणिद्वन्द्वसमर्चयाच्युतकथाः पाणिद्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु। कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम्। कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम्। जिघ्रघ्राणमुकुन्दपादतुलसी जिघ्रघ्राणमुकुन्दपादतुलसी मूर्धन् नम अधोक्षजम्। मूर्धन् नम अधोक्षजम्। हे लोकाः शृणुत प्रसूतिमरणव्याधेश्चिकित्सामिमाम्। योगज्ञाः समुदाहरन्ति मुनयो यां याज्ञवल्क्यादयः। अन्तर्ज्योतिरमेयमेकममृतम् कृष्णाख्यमापीयताम्। अन्तर्ज्योतिरमेयमेकममृतम् कृष्णाख्यमापीयताम्। तत्पीतं परमौषधम् वितनुते निर्वाणमात्यन्तिकम्। तत्पीतं परमौषधम् वितनुते निर्वाणमात्यन्तिकम्। हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः। हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः। संसारार्णवमापदूर्मि बहुलम् सम्यक् प्रविश्य स्थिताः। संसारार्णवमापदूर्मि बहुलम् सम्यक् प्रविश्य स्थिताः। संसारार्णवमापदूर्मि बहुलम् सम्यक् प्रविश्य स्थिताः। नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः। प्रावर्तयध्वं मुहुः। पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो नलस्तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः।
क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सतावको विजयते भूमावधूतावधिः विजयते भूमावधूतावधिः। बद्धेनाञ्जलिना न तेन शिरसा गात्रैः सरोमोद्गमैः बद्धेनाञ्जलिना न तेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन कण्ठेन स्वरगद्गदेन नयनेनोद्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततम् अस्माकं सरसीरुहाक्ष सततम् सम्पद्यतां जीवितम् सम्पद्यतां जीवितम्। हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणापारीण हे माधवा हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष मां हे गोपीजननाथ पालय परं जानामि न त्वां विना परं जानामि न त्वां विना परं जानामि न त्वां विना। भक्तापाय भुजङ्गगारुडमणिः त्रैलोक्य रक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणि रुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिः दिशतु नो गोपालचूडामणिः गोपालचूडामणिः। शत्रुच्छेदैकमन्त्रम् शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम्
వ్యసన భుజగ సందష్ట సంత్రాణ మంత్రం జిహ్వే శ్రీకృష్ణ మంత్రం జప జప సతతం జన్మ సాఫల్య మంత్రం. వ్యామోహ ప్రశమౌషధం వ్యామోహ ప్రశమౌషధం ముని మనోవృత్తి ప్రవృత్యౌషధం దైత్యేంద్రార్తికరౌషధం త్రిజగతాం సంజీవనైకౌషధం భక్తాత్యంతహితౌషధం భవభయప్రధ్వంసనైకౌషధం శ్రేయః ప్రాప్తికరౌషధం పిబ మనః శ్రీకృష్ణ దివ్యౌషధం పిబ మనః శ్రీకృష్ణ దివ్యౌషధం. ఆమ్నాయాభ్యసనాన్యరణ్యరుదితం వేదవ్రతాన్యన్వహం ఆమ్నాయాభ్యసనాన్యరణ్యరుదితం వేదవ్రతాన్యన్వహం మేదశ్చేదఫలాని పూర్తవిధయః సర్వే హుతం భస్మని తీర్థానామవగాహనాని చ గజస్నానం వినా యత్పదద్వంద్వాంభోరుహ సంస్మృతిర్విజయతే యత్పదద్వంద్వాంభోరుహ సంస్మృతిర్విజయతే దేవः స నారాయణః దేవः స నారాయణః. శ్రీమన్నామప్రోచ్య నారాయణాఖ్యం శ్రీమన్నామప్రోచ్య నారాయణాఖ్యం కేన ప్రాపుర్వాంఛితం పాపినోపి కేన ప్రాపుర్వాంఛితం పాపినోపి హానః పూర్వం వాక్ప్రవృత్తా న తస్మిన్ హానః పూర్వం వాక్ప్రవృత్తా న తస్మిన్ తేన ప్రాప్తం గర్భవాసాది దుఃఖం తేన ప్రాప్తం గర్భవాసాది దుఃఖం. మజ్జన్మనః ఫలమిదం మధుకైటభారే మత్ప్రార్థనీయమదనుగ్రహ ఏష ఏవ త్వద్భృత్య భృత్య పరిచారక భృత్య భృత్య భృత్యస్య భృత్య ఇతి మాం
त्वद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथ। नाथे नः पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा। नाथे नः पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा। सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति। यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदम्। यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदम्। सेवायै मृगयामहे नरमहो मूढा वराका वयम्। मूढा वराका वयम्। मदन परिहर स्थितिं मदीये मनसि मुकुंद पदारविन्दधाम्नि। हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारे। स्मरसि न चक्रपराक्रमं मुरारे। तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि। प्रावर्तय प्राञ्जलिरस्मि जिह्वे। प्रावर्तय प्राञ्जलिरस्मि जिह्वे। नामानि नारायण गोचराणि। इदं शरीरं परिणामपेशलम् पतत्यवश्यं श्लथसन्धिजर्जरम्। किमौषधैः क्लिश्यसि मूढदुर्मते। निरामयम् कृष्णरसायनं पिब। निरामयम् कृष्णरसायनं पिब। दारावाराकरसुता ते तनूजो विरिञ्चिः। स्तोता वेदः तव सुरगणो भृत्यवर्गः। प्रसादः मुक्तिः
माया जगदविकलं तावकी देवकी ते माता मित्रं बलरिपुसुतः त्वय्यतोऽन्यत् न जाने त्वय्यतोऽन्यन्न जाने। कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम्। कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम्। कृष्णेनामरशत्रवो विनिहताः कृष्णाय तुभ्यं नमः। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व माम्। हे कृष्ण रक्षस्व माम्। हे कृष्ण रक्षस्व माम्। तत्त्वं प्रसीद भगवन् कुरु मयि अनाथे। विष्णो कृपां परमकारुणिकः किल त्वम्। तत्त्वं प्रसीद भगवन् कुरु मयि अनाथे। विष्णो कृपां परमकारुणिकः किल त्वम्। संसारसागर निमग्नमनन्तदीनम् उद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि। पुरुषोत्तमोऽसि। नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा। वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम्। नमामि नारायण पादपङ्कजं करोमि नारायण पूजनं सदा। वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम्। श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्त प्रिय चक्रपाणि। श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्त प्रिय चक्रपाणि। श्रीपद्मनाभाच्युत कैटभारे
श्रीराम पद्माक्ष हरे मुरारे, श्रीराम पद्माक्ष हरे मुरारे, श्रीराम पद्माक्ष हरे मुरारे। अनंत वैकुंठ मुकुंद कृष्ण, गोविंद दामोदर माधवेति। अनंत वैकुंठ मुकुंद कृष्ण, गोविंद दामोदर माधवेति। वक्तुं समर्थोऽपि न वक्ति कश्चित्, अहो जनानां व्यसनाभिमुख्यम्, अहो जनानां व्यसनाभिमुख्यम्। ध्यायन्ति ये विष्णुमनन्तमव्ययम्, हृत्पद्ममध्ये सततं व्यवस्थितम्। समाहितानां सतताभयप्रदम्, ते यान्ति सिद्धिं परमाञ्च वैष्णवीम्, ते यान्ति सिद्धिं परमाञ्च वैष्णवीम्। क्षीरसागर तरंग शिखरासार तारकित चारुमूर्तये, क्षीरसागर तरंग शिखरासार तारकित चारुमूर्तये। भोगि भोग शयनीय शायिने, भोगि भोग शयनीय शायिने। माधवाय मधुविद्विषे नमः। यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ, मित्रे द्विजन्मवर पद्मशरावभूताम्। तेनाम्बुजाक्ष चरणाम्बुज षट्पदेन, राज्ञा कृता कृतिरियं कुलशेखरेण। राज्ञा कृता कृतिरियं कुलशेखरेण।